गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिनेत्राय नमः विष्णुकेताय नमः पद्मनाभाय नमः दामोदराय नमः शंकरजनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः कृष्णं तो भूतपिशाचाः ये ते मम बालकाः ये ते श्यामविरोधेन ब्रह्मकर्ममालभेते त्वं भोमं भुवः विश्वः उमः ॐ जनः वन्दवः ॐ चन्द्रोदयेयं भर्गो देवस्य धीमहि योजनप्रचोदयागमाभोज्योतिरसं ब्रह्म भोर्गोत्रं श्रीभगवदाग्नेय भगवत्प्रीतिरं शुभे स्वपने तृतीयमुहूर्ते श्री महाविष्णुराज्ञेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरागे श्वेतवराहकल्पे वैवस्वतन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोदक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्व्यावहारिक शान्तमानिनः श्रीगणनाथसंवत्सरे शुभपक्षे समुद्रशुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषणोत्तिष्ठायाम् अस्यां शुभदिवयजमानस्य गोत्रस्य नाम्नस्य गौतमसुभद्रस्य गोपालाचरणस्य सत्यवतीनाम्नस्य यामिनीनाम्नस्य धामिनीनाम्नस्य तथाकुटुम्बानां गौतमसुभद्रस्य अनिलामाचार्यनाम्नस्य लक्ष्मीनरसिंहनाम्नस्य तथाकुटुम्बानां गौतमसुभद्रस्य कृष्णमाचार्यनाम्नस्य सूर्यमणिनाम्नस्य ऐश्वर्यनाम्नस्य हेमन्तनाम्नस्य तथाकुटुम्बानां ब्रह्मसुभद्रस्य अमरदीपनाम्नस्य कल्याणनाम्नस्य अशोकचार्यनाम्नस्य लक्ष्मीबाईनां सन्तोषमार्गान्वितनामः ज्योतिनाम्नस्य कार्तिकेयनाम्नस्य भानुप्रियानाम्नस्य स्वातिनाम्नस्य सहकुटुम्बानां उपनयनगोत्रस्य अशोकयादवनाम्नस्य रूपालयान्यस्य कौशिकनाम्नस्य तोरल्यादवनाम्नस्य सहकुटुम्बानां सुकर्णसुभद्रस्य चन्द्रमूर्तिनाम्नस्य वैशालीनाम्नस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरामनारायणाम्नस्य श्रीदेवीनाम्नस्य साईमनस्विनाम्नस्य साईमनोग्नान्यस्य सहकुटुम्बानां चरसालगोत्रस्य नारायणान्यस्य अन्नपूर्णानान्यस्य श्रीशांसायनान्यस्य कृष्णसायनान्यस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनान्यस्य उमानान्यस्य साईप्रीतं रेड्डान्यस्य सहकुटुम्बानां विकनलगोत्रस्य शरचन्द्रारेड्डान्यस्य सुप्रियानान्यस्य विकानान्यस्य भगवान् रेड्डान्यस्य शोभानान्यस्य सहकुटुम्बानां कुर्मलगोत्रस्य हर्षवर्धन रेड्डान्यस्य मनीषानान्यस्य नरसिंहरेड्डान्यस्य इंदुमतीनान्यस्य सहकुटुम्बानां साख्यानगोत्रस्य श्रीशरणान्यस्य विजयलक्ष्मीनान्यस्य श्रीकान्तान्यस्य अनुषानान्यस्य वर्णिकानान्यस्य श्रीनाथनान्यस्य श्रवणगिनान्यस्य सहस्रान्यस्य सहकुटुम्बानां कश्यपपुत्रस्य मुकेश जयसिंहनान्यस्य सोनीनान्यस्य विकासान्यस्य अभिषेकान्यस्य सहकुटुम्बानां चरुकुनल्लगोत्रस्य महिपाल रेड्डान्यस्य मञ्जरानान्यस्य यशवन्त रेड्डान्यस्य कवितानान्यस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोहरनान्यस्य सुजातानान्यस्य कृष्णानाम्नस्य बालाजी वेङ्कटनां सहकुटुम्बानां दामोदरभद्रस्य वेङ्कटरमणानाम्नस्य लक्ष्मीनाम्नस्य सहकुटुम्बानां अभुवनस्य गोत्रस्य वंशीकृष्णनाम्नस्य हिमदानाम्नस्य सहकुटुम्बानां वैद्युतीयमहर्षिभद्रस्य विजयकुमारनाम्नस्य कल्याणनाम्नस्य विष्णुवर्णिकानाम्नस्य जीवन जोगिनाम्नस्य सहकुटुम्बानां
विपरीतशब्दगोत्रस्य विकासनन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवनन्दस्य सहकुटुम्बानां अक्षतलगोत्रस्य भानुशङ्करनायनन्दस्य अनितानायनन्दस्य रवि आनन्दनायनन्दस्य अनितानायनन्दस्य सहकुटुम्बानां मिगुलपालपत्रस्य मल्लेशनन्दस्य नागवन्नन्दस्य परमेश्वरनन्दस्य साहित्यनन्दस्य माधवनन्दस्य सहकुटुम्बानां विपलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मोनिकानन्दस्य ज्ञानतीर्थनन्दस्य वेङ्कटरामनन्दस्य श्यामलानन्दस्य सहकुटुम्बानां गोत्रस्य नरेशनन्दस्य नागनायनन्दस्य मनेश्वरनन्दस्य सत्विकनन्दस्य मन्विकनन्दस्य अनम्मानन्दस्य सहकुटुम्बानां पैडिपालगोत्रस्य बाबुरावनन्दस्य शिवकुमारनन्दस्य कृष्णकुमारनन्दस्य ऋषिकेशनन्दस्य कृष्णगिरिनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमाधुरीनन्दस्य प्रियानन्दस्य रोहितानन्दस्य सहकुटुम्बानां सहकुटुम्बानां पुष्पनेलगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहर्षनन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां यालकलगोत्रस्य मोहनरेड्डिनन्दस्य गीतानन्दस्य श्रीलवनीतिनन्दस्य वेणुगोपाल रेड्डनन्दस्य उमादेवीनन्दस्य हर्षवर्धन हरिवर्धन रेड्डं सहकुटुम्बानां पद्मनेलगोत्रस्य शिवप्रसादनन्दस्य पशुपनेलगोत्रस्य शिवप्रसादनन्दस्य स्वादिनन्दस्य सौर्यतेजानन्दस्य सुब्बारावनन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य पनिरामनन्दस्य शेषानन्दस्य वेङ्कटश्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य अनितानन्दस्य शशिधरगौडनन्दस्य सतीशगौडनन्दस्य चरितनन्दस्य आदित्यगौडनन्दस्य ऋतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौडनन्दस्य स्वरूपिणन्दस्य साहित्यजयगौडनन्दस्य संगीतानन्दस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दस्य अरुणानन्दस्य फल्लूरिनन्दस्य सहकुटुम्बानां
अश्विनीनगोत्रस्य शिवप्रसादनाम्नस्य स्वातिनाम्नस्य सौर्यतेजनाम्नस्य कौण्डिन्यगोत्रस्य श्रीधरगौण्डाम्नस्य राधिकानाम्नस्य सौम्यानाम्नस्य विजयसाईगौण्डाम्नस्य संगीतानाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौण्डाम्नस्य स्वरूपेणाम्नस्य साहित्यजगौण्डाम्नस्य संगीतानाम्नस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनाम्नस्य भमानाम्नस्य फल्गुनीनाम्नस्य सहकुटुम्बानां रामादिगोत्रस्य सन्दीपनाम्नस्य श्रावणीनाम्नस्य श्रेयांसायनाम्नस्य सहकुटुम्बानां पार्श्वनब्रह्मर्षिगोत्रस्य नागराजनाम्नस्य श्रीलतानाम्नस्य शिवकुमारनाम्नस्य आकाङ्क्षानाम्नस्य सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनाम्नस्य वक्रदेवीनाम्नस्य वृद्धेनाम्नस्य सुष्मानाम्नस्य निर्वीनाम्नस्य सहकुटुम्बानां नागस्य गोत्रस्य कान्तिस्वरूपात्रानाम्नस्य प्रबलिनाम्नस्य यान्नाम्नस्य सहकुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररामाम्नस्य सत्यवतीनाम्नस्य लोकेशान्तनाम्नस्य पूजनाम्नस्य नीलानाम्नस्य श्रीलतानाम्नस्य सूर्यनारायणमूर्तिनाम्नस्य कलाश्रीनाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनाम्नस्य सीतानाम्नस्य ऋत्विकानाम्नस्य साईरक्षितानाम्नस्य सहकुटुम्बानां पुनीलगोत्रस्य शिवशङ्करेणाम्नस्य ज्योष्ठानाम्नस्य साईशितानाम्नस्य अभिनवनाम्नस्य सहकुटुम्बानां जलहरगोत्रस्य पवनकुमारनाम्नस्य पद्मावतीकिरण्मयाम्नस्य सान्विनाम्नस्य सहकुटुम्बानां वसिष्ठमहाशिवगोत्रस्य किरणकुमारनाम्नस्य प्रियाङ्कानाम्नस्य दीक्षितानाम्नस्य जयरामरणं सहकुटुम्बानां दक्षिणमहाबलिगोत्रस्य दक्षिणमहाबलिगोत्रस्य शङ्करनाम्नस्य लक्ष्मीदेवीनाम्नस्य मनोहरनाम्नस्य भानुतेजनाम्नस्य मिहिरानाम्नस्य गौतमनाम्नस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरामाम्नस्य सुवर्णनाम्नस्य संहितानाम्नस्य चरितानाम्नस्य सहकुटुम्बानां वार्तुलसगोत्रस्य साम्बस्वतीपट्टनाम्नस्य शैलजानाम्नस्य श्राव्यनाम्नस्य श्रुतिनाम्नस्य प्रभादेवीनाम्नस्य सहकुटुम्बानां वसिष्ठमहार्षिगोत्रस्य साईदिनेशनाम्नस्य वसिष्ठमहार्षिगोत्रस्य साईदिनेशनाम्नस्य श्रावणीनाम्नस्य श्रीहानां सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रावनाम्नस्य रेणुकानाम्नस्य साईप्रेक्षनाम्नस्य प्रीतिनाम्नस्य सहकुटुम्बानां चन्नकुलगोत्रस्य सन्तोषकुमारललितनाम्नस्य वेङ्कटम्मानाम्नस्य सहकुटुम्बानां गौतमसगोत्रस्य पट्टाभिरामाचलनाम्नस्य माधवीनाम्नस्य सहकुटुम्बानां भार्गवसगोत्रस्य रविचन्द्रानाम्नस्य रामानीलानाम्नस्य सहकुटुम्बानां आत्रेयसगोत्रस्य एयमंसनाम्नस्य लक्ष्मीदिव्यानाम्नस्य लक्ष्मीप्रख्यानां सहकुटुम्बानां लौरवगोत्रस्य रवीन्द्रनाथरेड्डाम्नस्य सुभाषिनाम्नस्य निहारिकारेड्डिनाम्नस्य कार्तिकारेड्डिनाम्नस्य रामसुब्बारेड्डाम्नस्य नागलक्ष्मीनां सहकुटुम्बानां यशप्रसगोत्रस्य अनुजनाम्नस्य
कश्यपऋषिपत्रस्य प्रवीणकुमारनाम्नस्य उमानाम्नस्य ऋत्विक्नाम्नस्य मानसीनाम्नस्य सहकुटुम्बानां मुत्यम्बडिपत्रस्य सरोजिनीबाईनाम्नस्य भाग्यनाम्नस्य भाग्यनाम्नस्य श्रीनिवासनाम्नस्य कवितानाम्नस्य सिद्धार्थनाम्नस्य सहस्रनाम्नस्य सहकुटुम्बानां सोमराजगोत्रस्य इंदिराबाईनाम्नस्य मोहन शिवकुमारनाम्नस्य श्रुतिनाम्नस्य अभिषेकनाम्नस्य सहकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनाम्नस्य निर्मलानाम्नस्य नितीशनाम्नस्य प्रणेशनाम्नस्य सहकुटुम्बानां गोरसालगोत्रस्य अभिषेकनाम्नस्य रेणुकानाम्नस्य अदितिनाम्नस्य रियान्शनाम्नस्य सहकुटुम्बानां भारद्वाजगोत्रस्य ऋतुषनाम्नस्य उमानाम्नस्य विनायकनाम्नस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनाम्नस्य महेश्वरनाम्नस्य नक्षत्रनाम्नस्य आरुषनाम्नस्य सहकुटुम्बानां सूर्योदयगोत्रस्य विश्वनाथ प्रताप यादवनाम्नस्य सदनानाम्नस्य श्रेयांश यादवनाम्नस्य नितीक्ष यादवनाम्नस्य सहकुटुम्बानां पशुपतिगोत्रस्य अशोक कुमार शारदानाम्नस्य हरीशनाम्नस्य विक्टोरियानाम्नस्य दियानाम्नस्य स्निग्धानाम्नस्य सहकुटुम्बानां पश्चिमेटिगोत्रस्य अशोक कुमारनाम्नस्य शारदानाम्नस्य हरीशनाम्नस्य विक्टोरियानाम्नस्य दियानाम्नस्य स्निग्धानां सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानाम्नस्य मञ्जुनानाम्नस्य हरीशानाम्नस्य विक्टोरियानाम्नस्य दियानाम्नस्य स्निग्धानां सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानाम्नस्य मञ्जुनानाम्नस्य निरदनाम्नस्य तेजस्विनाम्नस्य नीलस्विनां देवांशं सहकुटुम्बानां वडगविश्वत्रस्य सत्यवतीदेवीनाम्नस्य हरिकुमारनाम्नस्य मणिकुमारनाम्नस्य श्रीगौरीनाम्नस्य निष्कानाम्नस्य अर्जुनाम्नस्य सहकुटुम्बानां पालकरनाम्नस्य रमेशनाम्नस्य श्रीरामनाम्नस्य सहकुटुम्बानां तोगट्लपत्रस्य दयानन्दयादवनाम्नस्य वरलक्ष्मीनाम्नस्य वाणीसुनन्दानाम्नस्य नागराजयादवनाम्नस्य सहकुटुम्बानां पूरमालवत्रस्य रोशन्नाम्नस्य हिन्दूनाम्नस्य अक्षितानाम्नस्य निष्ठानाम्नस्य सहकुटुम्बानां कर्णकुलगोत्रस्य साईकिरणाम्नस्य प्रतिभानाम्नस्य षण्मुख अन्दानाम्नस्य सहकुटुम्बानां पूरमालगोत्रस्य रोशन्नाम्नस्य हिन्दूनाम्नस्य अक्षितानाम्नस्य निष्ठानाम्नस्य सहकुटुम्बानां कर्णकुलगोत्रस्य साईकिरणाम्नस्य प्रतिभानाम्नस्य षण्मुखानन्दानां सहकुटुम्बानां भूसरगोत्रस्य नरसिंहनाम्नस्य विजयलक्ष्मी चन्द्रशेखरनाम्नस्य लतानाम्नस्य सहकुटुम्बानां भूसरगोत्रस्य गीताश्रीनाम्नस्य राजनाम्नस्य चन्द्रहासनाम्नस्य पुनर्रविनाम्नस्य सहकुटुम्बानां भारद्वाजगोत्रस्य रतन बाल्डनाम्नस्य
रतन बालानंदस्य संध्या रविनंदस्य ऐश्वर्यानंदस्य हर्षितानंदस्य कार्तिकेय राजनंदस्य धनब्रह्मानंद जमदग्निपत्रस्य शंकर रावनंदस्य शोभा राणीनंदस्य शिवकुमार नंदस्य राधिका नंदस्य गायत्री नंदस्य महेश नंदस्य श्रीयानंदस्य सहकुटुंबानां कौंडिन्यपत्रस्य जयराम गौडनंदस्य राणी नंदस्य अरुण कुमार नंदस्य लिखिता नंदस्य हर्षवर्धन नंदस्य सहकुटुंबानां चंद्रपालपत्रस्य हरिप्रसाद रेड्डी नंदस्य ज्योतिनांश जितेंद्र प्रसाद रेड्डी नंदस्य विनीत प्रसाद रेड्डी नंदस्य सहकुटुंबानां कलशरामभद्रस्य योगमालानंदस्य लतादेवी नंदस्य रुद्रनंदस्य अगिर्नंदस्य धनकुर्मानं कौंडिन्यभद्रस्य वासुगुणनंदस्य काव्यानंदस्य प्रणालीनंदस्य शस्त्रीनंदस्य जयकुर्मानं आरुष्यभद्रस्य हनुमन्तनंदस्य लक्ष्मीनंदस्य पार्थानंदस्य स्वातिनंदस्य रुक्मिणीनंदस्य आदित्यानंदस्य सहकुटुंबानं सनातनगोत्रस्य रघुचारिणंदस्य लावण्यनंदस्य दीपकनंदस्य पवननंदस्य चंद्रचारिणं सहकुटुंबानं सनातनगोत्रस्य लोकश्रीनंदस्य रुणनंदस्य वेन्नलनंदस्य देयम्मानं सहकुटुंबानं पुनर्नलगोत्रस्य कोटीश्वर रावणंदस्य देशकुमारनंदस्य वेंकटसायिनंदस्य हर्षितानंदस्य सहकुटुंबानं कार्तिक गोत्र संध्या राणीनंदस्य रविनंदस्य भास्कर नंदस्य सहकुटुंबानं पालके गोत्रस्य सोमय्यनंदस्य रूपादेवीनंदस्य शरण्यनंदस्य लिप्तेशनंदस्य लिंगेशनंदस्य सहकुटुंबानं शिवगोत्रस्य साईकिरणनंदस्य हेमलतानंदस्य जलदनंदस्य पद्मानं सहकुटुंबानं मुदुरपालगोत्रस्य सुधाकरिणंदस्य सरोदनंदस्य वंशीकृष्णनंदस्य हरिभूषणनंदस्य स्वरा बेबीनंदस्य मयूखानंदस्य सहकुटुंबानं टंगुटोरिगोत्रस्य वरुणकुमारेड्डिनंदस्य पुष्पानंदस्य तन्मयनंदस्य मदनमोहन रेड्डनंदस्य भूलक्ष्मीदेवीनंदस्य सहकुटुंबानं विद्रुपालगोत्रस्य सुधाकरसरोजनस्य वंशीकृष्णं हरिवेङ्कटालयं मयूरनं सहकुटुंबानं टंगुटोरिगोत्रस्य वरुणकुमारेण पुष्पं तन्मयनं मदनमोहन रेड्डनंदस्य भूलक्ष्मीदेवीनंदस्य सहकुटुंबानं टंगुटोरिगोत्रस्य कौंडिन्यभद्रस्य धनचक्रङ्गवर्णनंदस्य राजेश्वरीनंदस्य हर्षवर्धनवर्णनंदस्य सहकुटुंबानं धनात्मगोत्रस्य सिद्धार्थनंदस्य वेदर्शिनंदस्य शोभारायणं सहकुटुंबानं मोदनालभद्रस्य राम गोपाल रेड्डनंदस्य मोदनालभद्रस्य राम गोपाल रेड्डनंदस्य श्रावणनंदस्य गोवर्धन रेड्डनंदस्य विजयलक्ष्मीनं सहकुटुंबानं मार्कंडेय गोत्रस्य
वेणुगोपालस्य वेणुगोपालस्य वाणेश्रीनन्दस्य विनेत्रांगस्य प्रत्युषानंस्य धनकुटुम्बानां कुमारवर्गस्य अक्षतरेणांगस्य पद्मानांगस्य राजेश्वरीनस्य नम्रतानं सहकुटुम्बानां वेदपालवर्गस्य रविशङ्करनन्दस्य राजेन्द्रनन्दस्य महामहेश्वरनन्दस्य विजयलक्ष्मणं सहकुटुम्बानां वसिष्ठवर्गस्य विश्वनाथ रवीन्द्रनन्दस्य विश्वनाथ रवीन्द्रनन्दस्य निर्मलानंद संकीर्तन सहकुटुम्बानां भारद्वाजवर्गस्य मधुनारायणनन्दस्य निखिलानन्दस्य सहकुटुम्बानां कश्यपवर्गस्य रमादेवीनन्दस्य मनोहरानन्दस्य सूर्य रावणस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य श्रीहरिहर भास्कर पल्लमराजशर्मानन्दस्य मीनाक्षी देवीनन्दस्य जयश्रीनं सहकुटुम्बानां टङ्गुटलवर्गस्य संतोषिनन्दस्य यशस्वीनन्दस्य मीनाक्षी देवी कौण्डिन्यवर्गस्य टङ्गुटलवर्गस्य संतोषिनं महर्षिनन्दस्य हंसिनेरेड्डिनन्दस्य प्रचेतरेड्डिनं सहकुटुम्बानां कौण्डिन्यवर्गस्य वासन्तगौडनन्दस्य साहित्यनन्दस्य दीपनशिवनन्दस्य दक्षिणनन्दस्य साहित्यनं सहकुटुम्बानां मनोहरवर्गस्य वीरप्रवीणं चितनानन्दस्य सारस्वनिर्वाणं सहकुटुम्बानां संजयकुमारं चन्दानं सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानां नागेन्द्र महाज्योतस्य रजनीकुमारं मनीषनं श्रीनिकानं सुधीर्णं ध्रुवनं गौतमकुमारं सहकुटुम्बानां गौतमशिवस्य परिकुमारस्य सौलिनन्दस्य वेङ्कटनागरेशं सहकुटुम्बानां सतिकटवर्गस्य राजेन्द्रनन्दस्य सुलेखानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनन्दस्य कलावतीनन्दस्य सहकुटुम्बानां देवत्रस्य वीरवेङ्कटसत्यनारायणवर्मानन्दस्य वाणीनन्दस्य सुजनवर्मानन्दस्य लक्ष्मीश्रुतिनं दयानं श्रीशीनं सहकुटुम्बानां सूर्यकुलवर्गस्य राजेन्द्रनन्दस्य सुरेखानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनं कलावतीनं सहकुटुम्बानां गौतमदेवत्रस्य फणिकुमारस्य सौजन्यनन्दस्य वेङ्कटनागरेशं सहकुटुम्बानां नागेन्द्र महाधिपत्रस्य रंजित कुमार रमेशा मनीषानंद वेंकटानंद धीरनंद ध्रुवनंद गौतम कुमार सहकुटुम्बानां वरिष्ठगोत्रस्य वेंकट सोमराजुनंद शिल्पानंद दियानंद अर्जुनंद सहकुटुम्बानां श्रीवत्सगोत्रस्य जगन्मोहनरावनंदस्य भावनानंदस्य साई मानसानंदस्य भारतीनंद सहकुटुम्बानां राजनगोत्रस्य श्रीकल्याणानंदस्य सदानंदस्य श्रीवैष्णवनंद सहकुटुम्बानां रेणुगोत्रस्य अश्विनरेड्डनंदस्य पावननंदस्य टीम रेड्डं श्रेयांशरेड्डं सहकुटुम्बानां बीदरगोत्रस्य राकेशनं सहकुटुम्बानां दुर्गाप्रसादनंदस्य सुब्बलक्ष्मी यशवंत वेंकट साईकुमारनंदस्य शांतकुमारश्रीनं सहकुटुम्बानां अग्निमित्रनंदस्य श्रुतिनंदस्य आरक्षनंदस्य ज्ञानेश्वरनंदस्य रत्नमालनं सहकुटुम्बानां परिकिगोत्रस्य अरुणकुमारनंदस्य बबीतानंदस्य गुणाध्यानं गुणवर्धनं सहकुटुम्बानां परिकिगोत्रस्य अनिलकुमारनंदस्य सत्यश्रद्धानंदस्य विदेशवंशं वांशिकनंदस्य चंद्रकलानं सहकुटुम्बानां चरकुलभद्रस्य मोहनरेड्डनंदस्य श्रीतानंदस्य श्रीरवनीत्रनंदस्य श्रीलक्ष्मणनंदस्य राजारेड्डनं सहकुटुम्बानां कमलभद्रस्य रंगेगौडनंदस्य मंगमानं साईरामगौडनं लक्ष्मणं सहकुटुम्बानां श्रीचंद्रभद्रस्य वेंकटगुरुचरं कार्तिकनंदस्य मध्यमानंदस्य
महालक्ष्मी साईकृत्यनन्दस्य श्रीनिवासराणस्य सत्यवतीनन्दस्य सह कुटुम्बानां काप्रवेणुगोत्रस्य राजयानन्दस्य अन्यम्मानन्दस्य कृष्णनन्दस्य गङ्गम्मानन्दस्य श्रीकान्तनन्दस्य मुरळीनन्दस्य ज्योत्सानन्दस्य सह कुटुम्बानां पचकामगोत्रस्य राधाकृष्णनन्दस्य ममतानन्दस्य दीपकनन्दस्य ऐश्वर्यनन्दस्य वेङ्कटरामनन्दस्य लीलानन्दस्य सहकुटुम्बानां पद्मरेड्डिगोत्रस्य श्रीकान्तनन्दस्य ममतानन्दस्य श्रेयानन्दस्य पुष्परेड्डिगोत्रस्य श्रीकान्तनन्दस्य ममतानन्दस्य श्रेयानन्दस्य मुकुन्दनन्दस्य अनुराधानन्दस्य सह कुटुम्बानां कौंडिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारनन्दस्य हर्षिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीननन्दस्य नवीननन्दस्य अभिज्ञानन्दस्य सहकुटुम्बानां रेचल्यगोत्रस्य चन्द्रशेखररेड्डन्यस्य माधुरीनन्दस्य साईकृष्णरेड्डन्यस्य वज्रमानं सहकुटुम्बानां पालशेखरगोत्रस्य पुण्डयनन्दस्य हेमलतनन्दस्य सिद्धार्थसैलेन्द्रनन्दस्य भार्गवनन्दस्य चारुपाशनन्दस्य सुरतेजानन्दस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य रेचल्यगोत्रस्य चन्द्रशेखररेड्डन्यस्य माधुरीनन्दस्य साईकृष्णरेड्डन्यस्य वज्रमानन्दस्य सहकुटुम्बानां पालशेखरगोत्रस्य पुल्लगेनन्दस्य सिद्धार्थसैलेन्द्रनन्दस्य हेमलतनं भार्गवनन्दस्य चारुपाशनं सुरतेजानन्दस्य सर कौंडिन्यगोत्रस्य श्रीधरगौडनन्दस्य अजितानन्दस्य अश्वर्धनन्दस्य कन्यैनन्दस्य सहकुटुम्बानां रेचल्यगोत्रस्य प्रभाकरनन्दस्य पाणिश्रीनन्दस्य नाग ईश्वररेड्डिनन्दस्य सहकुटुम्बानां कौंडिन्यमुनिगोत्रस्य नरसिंहानन्दस्य सुमित्रानन्दस्य लक्ष्मीपतिनन्दस्य गीतानन्दस्य वेदानन्दस्य आराध्यानन्दस्य सहकुटुम्बानां त्रिगोलगोत्रस्य दण्ड वेङ्कटेश्वरनन्दस्य वेङ्कटरत्ननन्दस्य रमेशनन्दस्य सहकुटुम्बानां कणावनगोत्रस्य श्रीनिवासनन्दस्य पूर्णमानन्दस्य राहुलनन्दस्य रमेशनन्दस्य सहकुटुम्बानां बलिचट्लगोत्रस्य वेङ्कटेश्वरनन्दस्य
లక్ష్మీనందీశ్వర వెంకట సాయి చైతన్యనందీశ్వర సహకుటుంబానం రాఘవద్రస్య విజయకుమారనందీశ్వర నాగలక్ష్మి సంతోష్ కుమార్ ధనుజనందీశ్వర సాన్వినందీశ్వర శ్రేయానందీశ్వర राघवद्रस्य विजयकुमारनन्दस्य नागलक्ष्मी संतोष कुमार ధనుజనందీశ్వర సాన్వినందీశ్వర శ్రేయానందీశ్వర సాయికిరణందీశ్వర రాజేశ్వరనందీశ్వర ధనగుణమానం ఇంటబలభద్రస్య నాగరాజనందీశ్వర కృష్ణవినయందీశ్వర వినీతనందీశ్వర కీర్తనందీశ్వర రమణాంబనందీశ్వర సహగుణమానం గిరిరాజభద్రస్య गिरिराजभद्रस्य श्रीनिवास रणधराक्षणानन्दस्य आदित्यानन्दस्य पार्थसारथनन्दस्य सहकुटुम्बानां पुण्यभद्रस्य सुनीलनन्दस्य श्रीकरनन्दस्य धीरजनन्दस्य संजयनन्दस्य सहकुटुम्बानां रघुनाथभद्रस्य विजयगोपालनन्दस्य लक्ष्मीकुमारनन्दस्य शरत्चन्द्रनन्दस्य लाक्षनन्दस्य सिद्धार्थजयचन्द्रनन्दस्य सहकुटुम्बानां सतीशसूर्यभद्रस्य नागभूषणं सवितानन्दस्य वीरेन्द्रनन्दस्य सुमन श्रीनन्दस्य आश्रितनन्दस्य अनीशानन्दस्य आद्यानन्दस्य अयानन्दस्य सहकुटुम्बानां यभगोत्रस्य कुमारबाबुनन्दस्य प्रशान्तिनन्दस्य यजुर्वेदकुमारनन्दस्य वेङ्कटरमणानन्दस्य सहकुटुम्बानां आनन्दमनं सहकुटुम्बनं संगमगोत्रस्य मधुसूदन रावणस्य संगमगोत्रस्य मधुसूदन रावणस्य पद्मावती नन्दस्य हरिप्रसाद नन्दस्य मंजुरानन्दस्य घटनानन्दस्य चंद्रप्रकाशानंद ज्योत्स्ना प्रियानंदस्य देवेशानंदस्य सहकुटुम्बानां पैडिपालगोत्रस्य अमरेन्द्र रेड्डी नन्दस्य लिंगा रेड्डी नन्दस्य वसुमती नन्दस्य विजय भास्कर नन्दस्य चित्रगोत्रस्य किरणकुमारनन्दस्य माधवीनन्दस्य चिन्मयादित्यनन्दस्य
लिंगं नन्दस्य सुभद्रां सह ब्रह्माणं भागवतस्य लिंगं नन्दस्य लावण्यनन्दस्य चन्द्रनन्दस्य मणिहास्कन्दस्य सह ब्रह्माणं चण्डीश्वरभद्रस्य विवेकानन्दनन्दस्य लीलावतीनन्दस्य विक्रान्तनन्दस्य पद्मिनीनन्दस्य मनस्विनन्दस्य हर्षिलनन्दस्य सह कुटुम्बानां मेनोदभद्रस्य माधवीनन्दस्य सह कुटुम्बानां चण्डीश्वरभद्रस्य विवेकानन्दनन्दस्य लीलावतीनन्दस्य विक्रान्तनन्दस्य पद्मिनीनन्दस्य मनस्विनन्दस्य हर्षिलनन्दस्य सह कुटुम्बानां हर्षिलनन्दस्य सह कुटुम्बानां मेनोदभद्रस्य माधवीनन्दस्य सह कुटुम्बानां कलादिगोत्रस्य शेखरनन्दस्य सललितानन्दस्य तीक्षणं सह कुटुम्बानां कपिलमहेश्वरस्य राजेश्वरनन्दस्य पुष्पानन्दस्य अभिषेकनन्दस्य श्रुतिप्रियानन्दस्य आत्रेयगोत्रस्य वेङ्कटगोपलक्ष्मणनृत्यबालनागसुन्दरनन्दस्य वेङ्कटसूर्याश्रम सुब्बानन्दस्य लीला हरिप्रियानन्दस्य सह कुटुम्बानां लीला हरिप्रियानन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य मालतीनन्दस्य रश्मिकानन्दस्य सह कुटुम्बानां पुष्पनीलभद्रस्य साईनाथनन्दस्य माधवीनन्दस्य सह कुटुम्बानां कलांशगोत्रस्य धर्मेन्द्रनन्दस्य शोभानन्दस्य धर्मेन्द्रनन्दस्य शोभानन्दस्य अच्युतानन्दस्य राधिकानन्दस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनन्दस्य मालतीनन्दस्य रश्मिकानन्दस्य नितीशानन्दस्य ऋतिकानन्दस्य सह कुटुम्बानां भार्गवगोत्रस्य वंशीकृष्णनन्दस्य ललितानन्दस्य सह कुटुम्बानां काश्यपगोत्रस्य भट्टाभि रामारावनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य सह कुटुम्बानां लक्ष्मीनन्दस्य आदित्यरामनन्दस्य सह कुटुम्बानां रेचलभद्रस्य नरसिंहनन्दस्य ललितानन्दस्य वरुणकुमारनन्दस्य तरुणनन्दस्य
चंद्रानं सह कुटुम्बानाम् अक्षत्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणनन्दस्य सह कुटुम्बानां नागोडभद्रस्य श्रीनिवासन् दिव्यानन्दस्य वरुणतेजनन्दस्य सह कुटुम्बानां चण्डीश्वरगोत्रस्य अश्वत्थनन्दस्य प्रेमानन्दस्य राहुल नन्दस्य राकेश नन्दस्य श्यामला नन्दस्य निर्मला कुमारी नन्दस्य दिवाकर नन्दस्य अनिता नन्दस्य सह कुटुम्बानां बसवेश्वरगोत्रस्य रमेश कुमार नन्दस्य सुवर्णानन्दस्य कार्तिक नन्दस्य सह कुटुम्बानां तुम्मेदलगोत्रस्य कृष्णेय नन्दस्य निर्मला नन्दस्य शिवानी नन्दस्य सह कुटुम्बानां आत्रेयभद्रस्य आदित्यनन्दस्य निहारिकानन्दस्य सह कुटुम्बानां श्रीगोलभद्रस्य श्रीधरनन्दस्य प्रसन्नलक्ष्मी सन्तोषीनन्दस्य सुरेशनन्दस्य सह कुटुम्बानां सोलभद्रस्य महेन्द्रयादनन्दस्य कुमाराणीनन्दस्य स्नेहानन्दस्य साईशन्नन्दस्य मनोजनन्दस्य मल्लिकार्जुनन्दस्य पद्मानन्दस्य सह कुटुम्बानां कौशिकगोत्रस्य आलोककुमारन् संगीतकुमारीनन्दस्य हिमानीनन्दस्य दिव्यांजनन्दस्य कुमार नन्दस्य उषानन्दस्य महादेवन संदीपनन्दस्य सह कुटुम्बानां सनातनभद्रस्य बालयनन्दस्य जनाभवनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तमिश्रीलक्ष्मीनन्दस्य नवमीला श्रीलक्ष्मीनन्दस्य सह कुटुम्बानां वेदलसुभद्रस्य रामकृष्णनन्दस्य विजयलक्ष्मीनन्दस्य लक्ष्मीनन्दस्य अन्नपूर्णानन्दस्य सह कुटुम्बानां आर्यगोपालभद्रस्य वेङ्कटस्वामीनन्दस्य पद्मावतीनन्दस्य श्रीनन्दस्य आदित्यनन्दस्य संयमानन्दस्य येङ्गप्पानन्दस्य सह कुटुम्बानां अनन्तरशिवभद्रस्य रतननन्दस्य राजेश्वरनन्दस्य सह कुटुम्बानाम् अक्षन्द्रभद्रस्य नृसिंहनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य लक्ष्मीनन्दस्य साईशारदानन्दस्य सह कुटुम्बानां सना वेलिरेखलभद्रस्य वेङ्कटरेड्डनन्दस्य पद्मावतीनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यानन्दस्य संयमानन्दस्य वेङ्कप्पानन्दस्य सह कुटुम्बानां अनन्तरशिवभद्रस्य रतननन्दस्य राजेश्वरनन्दस्य सह कुटुम्बानां अक्षन्द्रभद्रस्य नरसिंहरामनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तनन्दस्य साईशरदानन्दस्य उदयनन्दस्य वेचलभद्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य जयादेवीनन्दस्य धन्वनागसाईश्रीनन्दस्य सह कुटुम्बानां वैजकलाभद्रस्य वेणुमाधवनन्दस्य मोहिनीचन्द्रनन्दस्य नित्यसाईश्रीनन्दस्य जयन्तसाईश्रीनन्दस्य सह कुटुम्बानां श्रीनिवासनन्दस्य मंजुरानन्दस्य साईकृष्णानन्दस्य अखिलानन्दस्य सह कुटुम्बानां मंजुरानन्दस्य साईकृष्णानन्दस्य अखिलानन्दस्य सह कुटुम्बानां काशीप्रश्वतस्य निखिलानन्दस्य लोचनानन्दस्य सह कुटुम्बानां
बालपर्वतस्य महेन्द्रनन्दस्य गीतानन्दस्य ऋषिक्रीडिनन्दस्य सहकुटुम्बानां यजकलभद्रस्य वैनमादनम्यस्य मोहिनीयन्त्रं चित्रसाहित्यं जैत्रसाहित्यं सहकुटुम्बानां बालकलभद्रस्य महेन्द्रगणस्य गीतनन्दस्य ऋषिक्रीडनं सहकुटुम्बानां चन्द्रोज्गोत्रस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरस्वामिनन्दस्य सहकुटुम्बानां लक्ष्मीनन्दस्य सहकुटुम्बानां शिवगोत्रस्य शङ्करराजनस्य शैलजनन्दस्य ओंकारनन्दस्य शिवारिणं सहकुटुम्बानां पुनिकलगोत्रस्य वेङ्कटनारायणनन्दस्य अतिसावित्रिनन्दस्य यतिराजश्रीनिवासनन्दस्य मोहिनं सहकुटुम्बानां पैडिपालगोत्रस्य कोटवीरवेङ्कटसत्यनारायणनन्दस्य श्रीलक्ष्मीनन्दस्य साई दुर्गाप्रसादनन्दस्य वेङ्कटतेजानन्दस्य सहकुटुम्बानां नागेश्वरगोत्रस्य श्रीनिवासनन्दस्य स्वातिरायणनन्दस्य शिखानन्दस्य हर्षिकानन्द सहकुटुम्ब सत्यक्रमगोत्रस्य भानुप्रकाशनन्दस्य नागरेखानन्दस्य योगानन्दस्य पाण्डुनन्दस्य भाग्यमानन्दस्य अक्षिन्द्रभद्रस्य भिक्षुवल्लभसत्यमानन्दस्य गार्गीगोत्रस्य श्रीनिवासनन्दस्य वसन्तनन्दस्य निहितनितिन्दनं सहकुटुम्बं गणावरं गोत्रस्य सायुनन्दस्य दक्षिणानन्दस्य हेमान्तरप्रसादनन्दस्य नन्दिनीनन्दस्य साईगिरिधरनन्दस्य सङ्गीतानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य पारिजातनन्दस्य वेङ्कटेश्वरनन्दस्य मञ्जुलानन्दस्य लक्ष्मीप्रसन्नानन्दं सहकुटुम्बानां पद्मलगोत्रस्य स्वप्नानन्दस्य नागचन्द्रनाथ नितिनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वेङ्कटेश्वरमणीन्द्रनन्दस्य अञ्जनी विजयकुसुमकुमारनन्दस्य विष्णुतेजकार्तिकं सहकुटुम्बानां कौण्डिन्यगोत्रस्य प्रदीपनन्दस्य पद्मावतनन्दस्य वासन्तीनन्दस्य बालमहेशं सहकुटुम्बानां कौशिकगोत्रस्य नागेश्वररावनन्दस्य माधुर्यानन्दस्य श्राव्यानन्दस्य श्रद्धानन्दस्य सहकुटुम्बानां श्रीभगवतात्मय भगवत्प्रीत्यसन्ध्यान्ति देवी पद्मदेवता पूजाञ्च करिष्ये ॐ ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचितसिंहासनार्थं दक्षिणमस्तेन पादयोः पार्श्वं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आसनं समर्पयामि शुद्धोदकस्नानं वस्त्रात् पुष्पं समर्पयामि यज्ञोपवीतार्थं नक्षत्रान् समर्पयामि अलङ्करणार्थं पुष्पं समर्पयामि मातङ्गश्रेष्ठ दिव्यपुष्पाधिवासिता पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः श्रीमात्रे महानानाविधा परिमलपत्र पुष्पपूजां करिष्ये ॐ ॐ जातवेदसे नमः यतो निदहति वेदः धनात्मरुजदति दुर्गा निस्वानारे वसन्तं दरिता यज्ञेतामज्ञवर्णान्तमसाद्यवन्तीं वैरोचनि अर्मफले चतुष्टां दुर्गां देवी गुन्दरमहं प्रपद्ये सुतरसुतरस्ये नमः अज्ञात्वं वारयानव्यो अस्मान् स्वस्ति दुर्गां निविस्वाहम् ओस्तपृथिवीव होराण उर्वेवः चोता
यमन्नासा कृणानुस्माकं भूत्वविद तनुहनां व्रतनादितकं दहमानमुग्रमग्निगुं मुवेम परमाद्रस्तात् सानाः परुदलति दुर्गानिव साक्षामद्देवो अधिदलिताचिग्निः प्रत्नोषिकमीड्यो अद्वरे दुतनाच्च होदानव्यसदच्चे स्वाञ्च अग्निः कलमं विप्रिय स्वास्मद्विन्दसोपरमाय दृष्ट्वा गोपिर्दुष्टमय्योनिसत्यन्दवे इन्द्रदुष्टमनिसञ्जयमानागस्य दृष्टमहितं वदानो वैष्णवीं लोक इहमादयन्ताङ्गात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ शान्तिः शान्तिः। धूपमाग्राभियान साक्षात् दीपनस्य नैवेद्यं आत्मनियं समर्पयामि। ओम मंत्रपुष्पं राजाय प्रतयदाहिने नमो वयं वै श्रवणाय कुर्महे शनैः कामकामाय मह्यं रामेश्वरो वै श्रवणोऽस्तु कुबेराय वै श्रवणाय महाराजाय नमः। ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोगमः अन्तश्चरति भूतेषु गुहायां विश्वमतिशतं यज्ञस्वं वशत्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुत्वं ब्रह्मत्वं ब्रह्मणि मन्दाभोज्यधिरसमुदं ब्रह्मभोर्भुवस्वरम् इदां सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमे अस्तु सदा शिवं वेदोक्तसुवर्णदिव्य मंत्रपुष्पं समर्पयामि। प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजां समर्पयामि। మా అంకుల్ రాలేదా ఇంకా? రాలేదు. సరే ఫోన్ చేయవా? అభిషేకం ఉందా? నమస్కారం సమర్పయామి. ఎక్కుదాం.